इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधि झा। आदौ मुख्याः वार्ताः। भारत फिनलैंड देशौ अद्य नवदिल्ल्यां विभिन्न विषयेषु विभिन्न सन्धेः आदानप्रदानम् अकुरुताम्। प्रधानमन्त्री श्री नरेन्द्र मोदी अब्रवीत् यत् भारत फिनलैंड देशयोः सर्वसम्मतिः अस्ति यत् केवलं सैन्यसङ्घर्षेण कस्यापि समस्यायाः निराकरणं न कर्तुं शक्यते। बिहारस्य मुख्यमन्त्री नीतीशकुमारः अद्य राज्यसभा निर्वाचनार्थं नामाङ्कनं कृतवान्। नेपालदेशे निर्वाचनं शान्तिपूर्वकं सुसम्पन्नम्। अबुधाबी इत्यत्र भारतीयदूतावासेन भारतीयनागरिकेभ्यः पश्चिमेशियायां प्रचल्यमानं संघर्षमभिलक्ष्य सतर्कतायै सुरक्षानिर्देशानां पालनाय च परामर्शो प्रदत्तः। अपि च क्रीडावार्तासु आईसीसी पुरुषाणां T20 विश्वकप स्पर्धामालिकायाम् अद्य सायंकाले मुम्बईनगरस्य वानखेड़े क्रीडाङ्गणे द्वितीय उपान्त्य स्पर्धायां भारतम् इंग्लैंड देशेन सह स्पर्धिष्यते। अथ वार्ताः विशदीकृत्य। भारत फिनलैंड देशौ अद्य नवदिल्ल्यां पर्यावरण सहकारः, प्रवास संचार सहभागित्वं, सांख्यिकी इत्यादिषु विभिन्न विषयेषु विभिन्न सन्धेः आदानप्रदानम् अकुरुताम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य फिनलैंड देशस्य राष्ट्रपतिना अलेक्जेंडर स्टब इत्यनेन सह विविध क्षेत्रेषु द्विपाक्षिक सहयोगं सुदृढं कर्तुं चर्चां विहितवान्। तौ बहुपाक्षिक मञ्चेषु सहकार्यं समेत्य परस्परहितस्य क्षेत्रीय वैश्विक विषयेषु अपि विचाराणाम् आदानप्रदानम् अकुरुताम्। स्वस्य संयुक्त वक्तव्ये प्रधानमन्त्रिणा मोदिना प्रोदीरितं यत् अद्य विश्वम् अस्थिरतायाः अनिश्चिततायाः च क्षणे वर्तते। सः अवोचत् यत् यूक्रेन देशात् पश्चिम एशिया पर्यन्तं विश्वस्य अनेकेषु प्रदेशेषु अविरतं संघर्षाः प्रचलन्ति। आज विश्व एक अस्थिरता और अनिश्चितता के दौर से गुजर रहा है। ऐसे ग्लोबल एनवायरनमेंट में भारत और यूरोप दुनिया की दो बड़ी डिप्लोमेटिक पावर्स अपने संबंधों के सुनहरे दौर में प्रवेश कर रहे हैं। हमारा बढ़ता सहयोग वैश्विक स्थिरता, विकास और साझा समृद्धि को नई मजबूती दे रहा है। प्रधानमन्त्री मोदी अब्रवीत् यत् भारत फिनलैंड देशयोः सर्वसम्मतिः अस्ति यत् केवलं सैन्यसङ्घर्षेण कस्यापि समस्यायाः निराकरणं न कर्तुं शक्यते। श्री मोदी वर्यः अवदत् यत् 2026-तमवर्षस्य आरम्भे ऐतिहासिकः भारत यूरोपीय संघ मुक्तव्यापार समन्वयः हस्ताक्षरितं गतः। सः अवोचत् यत् इयं सन्धिः निश्चप्रजं भारत फिनलैंड देशयोः मध्ये व्यापारं, निवेशं, प्रौद्योगिकी सहयोगं च इतोपि सुदृढं करिष्यति। 2026 की शुरुआत में ऐतिहासिक भारत यूरोपियन यूनियन फ्री ट्रेड एग्रीमेंट हुआ। ये एग्रीमेंट भारत और फिनलैंड के बीच ट्रेड, इन्वेस्टमेंट और टेक्नोलॉजी सहयोग को और प्रबल करेगा। डिजिटल टेक्नोलॉजी, इंफ्रास्ट्रक्चर और सस्टेनेबिलिटी जैसे क्षेत्रों में भारत और फिनलैंड महत्वपूर्ण साझेदार हैं। अवधेयास्पदं वर्तते यत् फिनलैंड देशस्य राष्ट्रपतिः भारतस्य 4 दिवसीय यात्रायै ह्यः नवदिल्लीं समागतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य नवदिल्ल्यां फिनलैंड देशस्य राष्ट्रपतिम् अलेक्जेंडर स्टब इत्येतं मिलितवान्। सामाजिक जनसञ्चारपटले डॉक्टर जयशंकरः दृढविश्वासं प्रकटितवान् यत् प्रधानमन्त्रिणा नरेन्द्र मोदिना सह फिनलैंड देशस्य राष्ट्रपतेः मेलनेन भारत फिनलैंड देशयोः सम्बन्धः इतोपि सुदृढो भविष्यति। बिहारस्य मुख्यमन्त्री अथ च जेडीयू अध्यक्षः नीतीशकुमारः अद्य राज्यसभा निर्वाचनार्थं नामाङ्कनं कृतवान्। नामाङ्कनमिदं पटनायां बिहार विधानसभायां सचिवस्य समक्षम् अभवत्। केन्द्रीय गृहमन्त्री अमित शाहः, भाजपेति दलस्य राष्ट्रिय अध्यक्षः नितिन नबीनः,
बिहारस्य उपमुख्यमन्त्री सम्राट चौधरी, विजय सिन्हा इत्यादयः वयोवृद्धनेतारः उपस्थिताः आसन्। श्रीकुमारः पूर्वमेव अघोषयत् यत् सः आगामी राज्यसभायाः निर्वाचने भागं ग्रहीष्यति, येन बिहारस्य प्रमुखः राजनीतिको विकासो भवेत्। सामाजिकान्तर्जालीयपटले श्रीकुमारः अवोचत् यत् बिहार विधान मण्डलस्य उभयसदस्यानाम् अपि च संसदः उभयसदस्यानां सदस्यः भवितुं तस्य अभिलाषा आसीत्। बिहारस्य जनैः सह तस्य सम्बन्धः इत्थमेव भविष्यति, नूतनसर्वकारस्य पूर्णसमर्थनं मार्गदर्शनं च करिष्यति इति सः आश्वासितवान्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नेपाले मतदानम् आधिकारिकरूपेण सायं 5 वादने समाप्तम्। प्रातः 7 वादनात् शान्तिपूर्णरीत्या मतदानं सम्पन्नम्। अस्माकं वार्ताहरैः संसूचितं यत् प्रातः 11 वादनं यावदेव 29 लक्ष मतदानम् अजायत। सुदृढा सुरक्षा व्यवस्था मतदानावधौ आसीत्। अबुधाबी नगरे भारतीय दूतावासेन UAE इत्यत्र स्थिताः सर्वे भारतीयाः नागरिकाः जागरूकाः शान्ताः भवेयुः, UAE अधिकारिणां सुरक्षा निर्देशान् पालयेयुः, पश्चिम एशियायाः द्वन्द्वस्य परिप्रेक्ष्ये आधिकारिक उपदेशान् पालनाय च आदेशः प्रदत्तः। परामर्शे उक्तं यत् असाधारण परिस्थितिं दृष्ट्वा वायुक्षेत्रं नियमित निर्धारित विमान प्रचालनं च अस्थायीरूपेण स्थगितम्। दूतावासेन उक्तं यत् संकटे स्थिताः भारतीयाः नागरिकाः स्वस्वविमानसेवाभिः सम्पर्कं कृत्वा एतानि विमानयानानि प्राप्तुं शक्नुवन्ति। कस्यापि प्रश्नस्य चिन्तायाः च कृते UAE इत्यत्र स्थिताः भारतीयाः नागरिकाः अविराम सहायता सेवया सह सम्पर्कं च कर्तुं शक्नुवन्ति। वाट्सएप संख्या वर्तते 800-46342। ट्रोल फ्री संख्या वर्तते धन 971543090571 इति। पश्चिमेशिया देशे द्वन्द्वः इतोपि तीव्रः अभवत्, यतः ईरान देशः संयुक्त US इस्राएल सैनिकानाम् आक्रमणानां मध्ये ऑपरेशन ट्रू प्रॉमिस 4 इत्यस्य 29तमं चरणं प्रारब्धम्। अद्य इस्राएल देशस्य रक्षाबलेन उक्तं यत् ईरान देशात् नैकानि प्रक्षेपास्त्राणि प्रक्षेपितानि। मध्य इस्राएल देशे येरूसलम क्षेत्रे वेस्ट बैंक इत्यस्य केषुचित् भागेषु च समुदायेषु आपत्सूचना यन्त्राणि सक्रियानि। यदि इस्राएल अमेरिका देशौ ईरानस्य शासनं पातयितुं प्रयतेते तर्हि इस्राएल देशस्य डिमेनु परमाणुस्थलं लक्ष्यीक्रियते। ईरान देशेन सञ्चेतितम्। ईरान देशात् आक्रमणानां मध्ये कतर देशः अवदत् यत् सम्बद्ध अधिकारिणः अस्थायी निवारक उपायरूपेण US दूतावासस्य समीपस्थान् निवासिनः निष्कासयन्तः सन्ति। सऊदी अरब देशेनापि उक्तं यत् तस्य वायु रक्षा व्यवस्थया नैकानि ड्रोन्स यन्त्राणि अवरोधितानि, नष्टानि च कृतानि। ICC पुरुषाणां T20 विश्वकप स्पर्धामालिकायाम् अद्य सायंकाले मुम्बईनगरस्य वानखेड़े क्रीडाङ्गणे द्वितीय उपान्त्य स्पर्धायां भारतम् इंग्लैण्ड देशेन सह स्पर्धिष्यते। क्रीडा सायं 7 वादने आरप्स्यते। अद्यतन स्पर्धायाः विजेता रविवासरे अहमदाबाद नगरस्य नरेन्द्र मोदी क्रीडाङ्गणे अन्तिम स्पर्धायां न्यूजीलैण्ड देशेन सह स्पर्धिष्यते। अन्ते पुनः मुख्यवार्ताः। भारत फिनलैण्ड देशौ अद्य नवदिल्ल्यां विभिन्न विषयेषु विभिन्न सन्धेः आदानप्रदानम् अकुरुताम्। नेपालदेशे निर्वाचनं शान्तिपूर्वकं सुसम्पन्नम् इति वार्ताः।